श्रीमद् वाल्मीकि रामायणं किष्किंधाकांडं पंचपंचाशः सर्गः हनुमत् वर्णित सुग्रीव सौगुण्यं असहमानो अंगदः सुग्रीव दोषानुद्दाटयन् तद् ग्रहण पूर्वं स्वप्रायोपवेशनं निश्चयं वानरान् प्रतिश्रावयन् प्रायमुपाविशत् तथा भूतोऽङ्गदे सबाष्वमोक्षं सुग्रीवं विनिन्दन्तः कपिवीरापि रामवनप्रवेशादि स्वप्रायोपवेशान्त सकलवृत्तान्तो घोषणेन गिरिधरीः पूरयन्तः प्रायमुपाविशन् श्रुत्वा हनुमतो वाक्यं प्रश्रितं धर्मसंहितं स्वामी सत्कारसंयुक्तं अंगदो वाक्यमब्रवीत् स्थैर्ययात्मनःशौचम् आनृशंस्य मतार्जवं विक्रमश्चैव धैर्यं च सुग्रीवे नोपपद्यते भ्रातुर्ज्येष्ठस्य यो भार्यां जीवतो महिषीं प्रियां धर्मेण मातरं यस्तु स्वीकरोति जुगुप्सितः कथं स धर्मं जानीते येन भ्रात्रा दुरात्मना युद्धायाभियुङ्क्तेन बिलस्य पिहितं सुखं यस्यात् पाणिगृहीतस्य कृतकर्मा महायशाः विस्मृतो राघवो येन सकस्य सुकृतं स्मरेत् लक्ष्मणस्य भयेनेह नाधर्मभयभीरुणाम् आदिष्टा मार्गितुं सीता धर्मस्तस्मिन् कथं भवेत् तस्मिन् पापे कृतज्ञे तु स्मृतिभिन्न चलात्मनि आर्यको विश्वसे जातु तत्कुलीनो विशेषतः राज्ये पुत्रं प्रतिष्ठाप्य सुगुणो विगुणोऽपि वा कथं शत्रुकुलीनं मां सुग्रीवो जीवयिष्यति भिन्नमन्त्रोपराद्वदश्चं भिन्नशक्ति कथं ह्यहं किष्किन्धां प्राप्य जीवेयम् अनाथैव दुर्बलः उपांशु दण्डेन हि मां बन्धनेनोपपादयेत् शतक्रूरो नृशंयश्च सुग्रीवो राज्यकारणात् बन्धनाच्छ वासादान्मे श्रेयः प्रायोपवेशनम् अनुजानन्तु मां सर्वे गृहं गच्छन्तु वानराः अहं वः प्रतिजानामि न गमिष्याम्यहं पुरीम् इहैव प्रायम् आशिष्ये श्रेयो मरणमेव मे अभिवादनपूर्वं तु राजा कुशलमेव च अभिवादनपूर्वं तु राघवो कुशलानि नौ चाप्यन्तातौ यवीयान्मे सुग्रीवो वानरेश्वरः आरोग्यपूर्वं कुशलं वाच्या मातारुमाच मे मातरं चैव मे ताराम् आश्वासयितुमर्हत प्रकृत्या प्रियपुत्रा सा सानुक्रोशा तपस्विनी विनष्टमिह मां श्रुत्वा व्यक्तं हास्यति जीवितम् एतावत् कृत्वा वचनं वृद्धांस्तानभिवाद्य च विवेश चाङ्गदो भूमौ रुदन्तर्मेषु दुर्मुखः तस्य संविशतस्तत्र रुदन्तो वानरशभाः नयनेभ्यः प्रमुचुरुष्णं वैवारि दुःखिताः सुग्रीवं चैव निन्दन्तः प्रशंसन्तश्च वालिनं परिवार्याङ्गदं सर्वे व्यवसन् प्रायमासितुं तद्वाक्यं वालिपुत्रस्य विज्ञाय प्लवगर्षभाः उपस्पृश्योदकं सर्वे प्राङ्मुखाः समुपाविशन् दक्षिणग्रेषु दुर्
दर्भेषु उदक उदक्तीरं समाश्रिताः मुमूषवो हरिश्रेष्ठा एतत्क्षममिति स्मः रामस्य वनवासं च क्षयं दशरथस्य च जनस्थानवदं चैव वदं चैव जटायुषः हरणं चैव वैदेह्या वालिनश्च वदं तया रामकोपं च वदतां हरीणां भयमागतं स संविशद् विशद्भिर्ब बहुभिर् महीधरो महद्विक महद्विक मह महाद्रिकूट प्रतिमै प्लवंगमैः बभूव सन्नादित निर्जरांतरो भृशं तदद्भिर् जल जलदैरि वांबरम् इत्याशे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये किष्किंधाकांडे पंच पंचाशः सर्गः।